गोष्टीचे नाव आहे मूर्खः अनुचरः। मूर्खः अनुचरः। कश्चन महाराजः आसीत्। तस्य राजभवने कश्चन वानरः आसीत्। सः वानरः महाराजस्य अतीव विश्वासपात्रम् अनुचरः। अतः तस्य राजभवने सर्वत्र अपि प्रवेशः आसीत्। एकदा महाराजः अन्तःपुरे निद्रां कुर्वन् आसीत्। तदा वानरः तत्र आगतवान्। सः निद्रागन्तस्य महाराजस्य समीपं गत्वा व्यजनेन विजनं कृतम् आरब्धवान्। अत्रान्तरे महाराजस्य वक्षस्थले एका मक्षिका उपविष्टा। वानरः व्यजनेन तां दूरीकर्तुं पुनः पुनः प्रयत्नं कृतवान्। तथापि मक्षिका ततः दूरं न गता। तदा सः स्वभावचपलः मूर्खः वानरः कुपितः सन्तीक्ष्णं खड्गं गृहीत्वा तस्याः उपरि प्रहारं कृतवान्। मक्षिका उड्डीय ततः गता। खड्गप्रहारेण महाराजस्य वक्षस्थलं द्विधा जातम्। तेन महाराजः मृतः अभवत्। तर ही संस्कृत गोष्ट आपल्याला कशी वाटली ते मला कमेंट्समध्ये सांगा आणि ऑल इन वन चॅनलला लाईक करा, सबस्क्राईब करा आणि शेअर करायला विसरू नका। धन्यवाद।